अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। बिहार राज्ये नीतीशकुमारस्य नेतृत्वयुतस्य मन्त्रिमण्डलस्य अन्तिमम् उपवेशनमद्य प्रशासन संघटन प्रक्रियानुगुणं नीतीशकुमारः त्यागपत्रं प्रयच्छेदिति सम्भाव्यमानम्। अपरत्र गृहगत विवादावधौ अद्य तेजस्वी पराजयस्य कुर्यात् समीक्षणम्। उत्तर क्षेत्रीय परिषदः समुपवेशनमद्य फरीदाबाद नगरे गृहमन्त्रिणः अमितशाहस्य उपस्थित्यां राज्य प्रशासनानां मध्ये समन्वय जल वितरणादिषु महत्वपूर्ण विषयेषु भवेत् गहना चर्चा इति सम्भाव्यमानम्। बांग्लादेशे पूर्वत्र प्रधानमन्त्रिपदासीनायाः शेख हसीना इत्येतस्याः अथ अन्येषाम् आरोपिणां कृते महत्वपूर्णः दिवसः अद्य। वैश्विकापराधाभिकरणेन मानवताविरुद्धापराधप्रकरणे स्वनिर्णयः अद्य ख्याप्येत। विदेशमन्त्री डॉक्टर एस जयशंकरः रशिया देशस्य विदेशमन्त्रिणं सर्गेई लावरोव इत्येतं सम्मिलेत्। भारत रशिया देशसम्बद्धेषु महत्वपूर्ण विषयेषु भवेद् द्वयोः मध्ये चर्चाविशेषः। अथ भारतीय लक्ष्यवेधकः कुशल दलाल इत्यसौ जीटी ओपन इंडोर इत्येतस्यां प्रतियोगितायां पुरुषवर्गे विजितवान् स्वर्णपदकम्। संयुक्त राज्यामेरिका देशस्य स्टीफन हैन्सन इत्येतं पराजितवान् असौ। साम्प्रतं वार्ताः विस्तृतीकृताः। बिहार राज्ये नीतीशकुमारस्य नेतृत्वयुतस्य मन्त्रिमण्डलस्य अद्य अन्तिमम् उपवेशनं भवेत्। प्रशासन संघटन प्रक्रियानुगुणं नीतीशकुमारः तावद् अद्य त्यागपत्रं प्रयच्छेत् इति सम्भाव्यमानमस्ति। अपरत्र गृहगत विवादावधौ तेजस्वी यादवः पराजयस्य नाम समीक्षणं कुर्यात्। उपराष्ट्रपतिः सीपी राधाकृष्णन् इत्यसौ सर्वाणि राजनीतिकदलानि परामृष्टवान् यत् सर्वैः स्ववचनादिकं संयमेन सह उपस्थापनीयमिति। असौ मतदातृपुनरीक्षणप्रक्रियायाः अनुषङ्गेण अथ बिहारनिर्वाचनस्य अनन्तरं विपक्षिदलपक्षतः विहितानि प्रतिकूलवक्तव्यानि आलक्ष्य पत्रकाराणां प्रश्नानाम् उत्तरणे निरूपितवान् यत् लोकतन्त्रे सर्वेषां पार्श्वे निजपक्षसम्बद्धस्य वचनविशेषस्य उपस्थापनार्थम् अधिकारः अस्ति, परं सर्वमेतत् संयमेन सममेव विधेयम् इति। I am totally out of party politics. Those who are in public, they should always control their emotions. That is very important, because people will always throw stones. Which tree is giving lot of fruits? So we should have that patience in public life. We need not answer to all the questions. They are having the right to ask any question. We got the right to give the answer or not to give the answer. That is the thing I told. उपराष्ट्रपति तावत् दिल्ल्याम् अचिरादेव जातं विस्फोटाक्रमणम् आश्रित्य दुःखमपि प्रकटितवान्। असौ सूचितवान् यत् आरक्षिबलानि अथ सुरक्षाभिकरणानि एतस्याः घटनायाः सवेगम् अन्वीक्षणं कुर्वन्ति इति। This is the terrorist. The police forces and the other forces, intelligence forces, have to be fortunate every time. Terrorist has to be fortunate at one time. That has happened. It is very painful, but that makes a big alert among all the agencies. They will do their best and they will curtail it in the future. गृहमन्त्री अमित शाह अद्य हरियाणा राज्यस्य फरीदाबाद स्थले उत्तर क्षेत्रीय परिषदः उपवेशनस्य अध्यक्षतां कुर्यात्। तावधि एतस्मिन् आयोक्ष्यमाणे उपवेशने हरियाणा हिमाचल प्रदेश पञ्जाब राज्यानां मुख्यमन्त्रिणः दिल्ली जम्मू कश्मीर लद्दाख प्रदेशानाम् उपराज्यपालाः अथ चण्डीगढ नगरस्य प्रशासकाः भागं स्वीकुर्युः। एषा हि परिषत् केन्द्रराज्यानां मध्ये सहयोगात्मकसंवादाय मञ्चं प्रयच्छेत्।
उत्तरक्षेत्रीयपरिषदः एतस्मिन् 32 उपवेशने राज्यप्रशासनानां मध्ये समन्वयप्रदानदिशि सम्बद्धानां विकासकार्याणां विषयेषु चर्चा सम्भाव्यते। राष्ट्रीय जनसंचार दिवसावसरे ह्यः भारतीय जनसंचार परिषदा दिल्ल्याः नेशनल मीडिया सेंटर इत्यत्र कार्यक्रमः आयोजितः। परिषदः प्रमुखायाः न्यायमूर्तिपदभूषितायाः रञ्जना प्रकाश देसाई इत्येतस्याः अध्यक्षतायाम् आयोजिते एतस्मिन् कार्यक्रमे केन्द्रीय सूचना प्रसारण मंत्री अश्विनी वैष्णवः, केन्द्रीय राज्यमन्त्री डॉक्टर एल मुरुगन इत्यसौ, प्रेस ट्रस्ट ऑफ इंडिया इत्याख्यस्य मुख्य कार्यपालकाधिकारी विजय जोशी इत्यसौ अथ सूचना प्रसारण मन्त्रालयस्य सचिवः संजय जाजू इत्यसौ च समुपस्थिताः आसन्। अत्र केन्द्रीय मंत्री अश्विनी वैष्णवः लोकतन्त्रे जनसंचारगतां भूमिकां महत्वपूर्णां निरूपितवान्। जनसंचारस्य विश्वसनीयतायाः स्थापनाय अथ भ्रामकसूचनानाम् अवधानतया सह निराकरणार्थमपि असौ आदिष्टवान्। सबसे पहले नेशनल प्रेस डे पर कंप्लीट प्रेस एंड मीडिया के जगत में जितने भी काम करने वाले हैं, जितने भी लोग जुड़े हुए हैं, उन सबको मैं बहुत बहुत हार्दिक अभिनंदन करता हूं, बधाई देता हूं। प्रेस का जो रोल है हमारे डेमोक्रेसी में बहुत ही महत्वपूर्ण रोल है। इसीलिए आज नेशनल प्रेस डे पे मिस इन्फॉर्मेशन को कैसे काउंटर करें, प्रेस की क्रेडिबिलिटी को कैसे स्ट्रेंथन करें, उस थीम पे व्याख्यान रखा गया था। अन्ताराष्ट्रियापराध न्यायाधिकरणम् अद्य बांग्लादेशस्य पूर्वत्र प्रधानमन्त्रिपदासीनायाः शेख हसीना इत्येतस्याः अथ अन्येषाम् आरोपिणां कृते वैश्विकापराधाभिकरणेन सम्बद्धे मानवताविरुद्धापराधप्रकरणे स्वकं निर्णयं श्रावयेत्। न्यायमूर्तिपदासीनस्य मोहम्मद गुलाम मुर्तुजा मजुमदार इत्येतस्य अध्यक्षतायाम् अद्य वादश्रवणं भवेत्। अवधातव्यमस्ति यत् सम्बद्धाः आरोपाः गतवर्षस्य जुलाई ऑगस्ट इत्येतयोः मासयोः छात्रनेतृत्वयुतात् विद्रोहात् उत्पन्नाः अभवन्। तावत् तस्मिन्नेव समये अभियोजकानाम् आरोपः आसीत् यत् तात्कालिकेन अवामी लीग इत्येतस्य प्रशासनेन प्रदर्शनकारिणां हिंसककार्याणां दमनं कृतमासीत् इति। विदेशमन्त्री डॉक्टर एस जयशंकरः रशियादेशस्य विदेशमन्त्रिणं सर्गेई लाव्रोव इत्येतम् अद्य सम्मेलयेत्। भारत-रशियादेशसम्बद्धेषु अनेकमहत्वपूर्णविषयेषु द्वयोः मध्ये चर्चाविशेषः तत्र भवेत्। गुरु तेग बहादुर वर्यस्य जीवनम् अवलम्ब्य लिखितस्य पुस्तकस्य ह्यः विमोचनं जातम्। दिल्ल्याः शिक्षामन्त्री आशीष सूद इत्यसौ पुस्तकविमोचनकार्यक्रमे संसूचितवान् यत् दिल्ली प्रशासनं 5 लक्षसंख्याकानि सिख गुरुसम्बद्धानि पुस्तकानि युवजनेभ्यः प्रदास्यति इति। केन्द्रीयमन्त्री रवनीत सिंह बिट्टू इत्यसौ अपि एतस्मिन् कार्यक्रमे एव सूचितवान् यत् केन्द्रप्रशासनं तावत् सिखधर्मस्य अपि प्रचारप्रसारदिशि बहु किमपि अनुष्ठितवत्। तेन उक्तं यत् गुरुवर्यस्य सार्ध-300तमं हौतात्म्यवर्षं वयं सश्रद्धं समाचरिष्यामः इति। भारतीय वायुसेना ह्यः प्रभृति फ्रांसदेशस्य मोंट डी मार्सन इत्यत्र द्विपक्षस्तरीयाभ्यासस्य 8मं संस्करणम् आरब्धवती। वस्तुतः भारतीय वायुसेनायाः समूहः फ्रांसदेशस्य वायुवन्तरिक्षसेनया सह आयोजयिष्यमाणे द्विपक्षस्तरीय वायवीयाभ्यासे भागं ग्रहीतुं पूर्वमेव फ्रांसदेशं सम्प्राप्तवान्। एषः हि अभ्यासः नवम्बर मासस्य 27 दिनाङ्कं यावत् भविष्यति। एतस्य अभ्यासस्य नाम गरुड 25 इत्यस्ति, यस्मिन् सुखोई 30 MKI इत्येवं विधानि योद्धृविमानादीनि सम्मिलितानि भविष्यन्ति। एषः अभ्यासः देशद्वयसेनान्तः सञ्चालनक्षमताः संवर्धयिष्यति अथ उभयोः देशयोः मध्ये रक्षासहयोगान् दृढतरान् विधास्यति। जुलाई मासतः सेप्टेम्बर मासं यावत् विनिर्धारिते गतमासत्रयात्मके अवधौ अधिभारतं वृत्तिविरहिता प्रातिशत्यं 5.2 जातमस्ति। सांख्यिकीयमन्त्रालयेन विज्ञापितानाम् आकलनानाम् अनुसारेण भारते 15 वर्षवयोमितानां ततः अधिकवर्षवयोमितानां च जनानां वृत्तिविरहित्वम् अपचीय प्रतिशतं 5.2 अभवत्। ध्यातव्यमस्ति यत् इतः पूर्वं प्रख्यापिते मासत्रये नाम एप्रिल् मासतः जून् मासं यावत् विनिर्धारिते अवधौ 5.4 मानम् आसीत्। मन्त्रालयसम्बद्धस्य आधिकारिकवक्तव्यस्य अनुसारेण ग्रामीणश्रमिकवेतनभोगिवृत्तिषु यथम् उपचितिः जाता,
अत एव वृत्तिविरहिता प्रातिशत्ये अपेक्षया न्यूनता अपि अंकिता अभवत्। संयुक्त राज्य अमेरिका देशस्य पक्षतः आरोपितात् बृहत्स्तरीय वाणिज्यिक प्रवर्तनात् पश्चादपि भारतीय अर्थव्यवस्था जगति सर्वतः द्रुतगत्या प्रवर्धमाना अर्थव्यवस्थात्वेन अभिज्ञाता स्यात्। एतस्य अर्थः अस्ति यत् बृहत्स्तरीय वाणिज्यिकरूपं प्रभूतं भारं वोढ्वा अपि भारतार्थव्यवस्था सम्यक् स्थित्याम् अस्ति इति। वस्तुतः चिरमेव प्रतिष्ठितेन अर्थव्यवस्था मानाङ्कप्रदात्रा मूडीज इत्याख्येन अभिकरणेन स्वके ग्लोबल मैक्रो आउटलुक रिपोर्ट इत्याख्ये प्रतिवेदने एवं ख्यापितमस्ति। एतत् प्रतिवेदनानुसारेण भारतं 27-द्विसहस्रतमाब्दं यावत् प्रतिशतं षड्मितियुतेन विकासेन सह विकासशील समूहान्वितेषु 20 देशेषु सर्वतः द्रुतगत्या प्रवर्धमानार्थव्यवस्थात्वेन सम्मुखमागच्छेत्। तावदेतस्मिन्नेव प्रतिवेदने विज्ञापितमस्ति यत् चीनदेशस्य विकासः प्रतिशतं 5तः सपाद चतुर्मितं यावत् भवेत् इति अनुमितमस्ति। संयुक्त राज्य अमेरिकी लॉस एंजलिस इत्याख्ये नगरे अनारतं प्रबल झञ्झावातवशात् भृशं वृष्टेः भूस्खलनस्य च सङ्कटं समापन्नमस्ति। एवं भूता स्थितिः वस्तुतः ऐषमः जनवरी मासे एव विनाशिना दावानलेन दुष्प्रभावितेषु क्षेत्रेषु अनुभूयमानमस्ति। यद्यपि तत्रत्येन प्रशासनेन जलविप्लवस्य भूस्खलनस्य च भावि क्षतिमनुमीय एतन्निराकरणार्थं यथासम्भवं पदक्षेपाः विहिताः सन्ति। तावत् तत्र ऋतुविज्ञानविभागानुसारेण एतत् सप्ताहान्तं यावत् वृष्टेः सम्भावना तत्र ख्याप्यमाना अस्ति। कोलकाता नगरस्य ईडन गार्डन्स इत्याख्ये क्रीडाङ्गणे आयोजितायां क्रिकेट निकषस्पर्धायां दक्षिणाफ्रिकादलेन भारतीयदलं 30 धावनाङ्कैः पराजितमस्ति। 24+100 धावनाङ्कानां लक्ष्यमनुसरत् भारतीयं दलं केवलं 9 क्रीडकहानि पुरस्सरं 93 धावनाङ्कान् एव अर्जितुं समर्थम् अभवत्। आहतग्रीवः शुभमन गिल इत्यसौ वेलनधारणे अशक्तः सन् क्रीडितुम् असमर्थः आसीत्। अतः अन्ततः भारतस्य पराजयः निश्चितः अभवत्। भारतस्य द्वितीयपर्यायार्थं तावत् वाशिङ्ग्टन् सुन्दरेण सर्वाधिकाः 31 धावनाङ्काः समर्जिताः। अतः अक्षर पटेलः 26 धावनाङ्कान् अर्जितवान्। सत्यपि उपयोगि प्रदर्शनद्वये अन्ये भारतीयक्रीडकाः यतः सम्यक् योगदानं न विहितवन्तः अतः भारतस्य पराजयः निश्चितः जातः। तावदेतेन हि जयेन दक्षिणाफ्रिकादलं निकषशृङ्खलायाः द्वयोः स्पर्धयोः प्रथमां स्पर्धां विजित्य अजेयम् अग्रसरत्वं प्राप्नोत्। एतस्यां हि स्पर्धायां दक्षिणाफ्रिकादलस्य साइमन हार्मर इत्यसौ कन्दुकक्षेपकः भारतीयान् 8 क्रीडकान् बहिष्कृत्य स्पर्धा क्रीडकत्वेन पुरस्कृतः जातः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।